श्री त्रिपुरसुन्दरी स्तोत्रम्। ध्यानं बालार्कमण्डलाभासां चतुर्बाहां त्रिलोचनां पाशाङ्कुशशराश्चापान् धारयन्तीं शिवां भजे। बालार्कयुततैजसां त्रिनयनां रक्ताम्बरोल्लासिनीं नानालङ्कृतिराजमानवपुषं बालेन्दुयुक्सेकरां हस्तैरिक्षुधनुसृणिं सुमसरां पाशं मुदा बिभ्रतीं श्रीचक्रस्थितसुन्दरीं त्रिजगतामाधारभूतां भजे। पद्मरागप्रतीकासां सुनेत्रां चन्द्रशेखरां नवरत्नलसद्भूषां भूषितापादमस्तकां पाशाङ्कुशौ पुष्पशरान् ददतीं पुण्ड्रचापकं पूर्णतारुण्यलावण्यातरङ्गितकलेबरां स्वसमानाकारवेशकामीशश्लेषसुन्दरां चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागश्रोणे पुण्ड्रेक्षुपाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदेकमातः। स्तोत्रं श्रीं बीजेनादबिन्दुद्वितयशशिकलाकाररूपे स्वरूपे मातर्मे देहि बुद्धिं जहि जहि जडतां पाहि मां दीनदीनम्। अज्ञानत्वान्तनासक्षमरुचिरुचिरप्लोससत्पादपद्मे ब्रह्मे साध्या सुरेन्द्रैः सुरगणविनतैः संस्तुतां त्वां नमामि। कल्पोऽसम्परणकल्पितताण्डवस्य देवस्य कण्डपरसोः परभैरवस्य पाशाङ्कुशैक्षवसरासनपुष्पबाणा ससाक्षिणी विजयते तव मूर्तिरेका। ह्रीङ्कारमेव तव नाम गृह्णन्ति एव मातः त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संसृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः। ऋणाङ्कानलभानुमण्डललसच्छ्रीचक्रमध्ये स्थितां बालार्कद्युतिभासुरां करतलैः पाशाङ्कुशौ बिभ्रतीं चापं बाणमपि प्रसन्नवदनां कौसुम्भवस्त्रान्वितां तां त्वां चन्द्रकलावतं समुकुटां चारुस्मितां भावये। सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिनरसिरुहयोः प्रणामः। किञ्चित् स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वौ चामरे च महतीं वसुधां दधाति। कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयंवरणमङ्गलदीपकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मन्नसि भक्तिमतां जनानां। शिवशक्तिः कामः क्षितिरदरविः शान्तकिरणः स्मरोऽहं सहस्रस्तदनु च परमारहरयः। अमीहृल्लेखाभिस्तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामवयवतां। कदा काले मातः कदय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं। प्रकृत्या मूकानामपि च कविता कारणतया सदा धत्ते वाणी मुखकमलताम्बूलरसताम्। इति श्री त्रिपुरसुन्दरी स्तोत्रं सम्पूर्णम्।